ॐ श्रीगणेशाय नमः। अथ श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियः श्रुते। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजौ सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रिजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्यां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। इति श्रीरामरक्षास्तोत्रमनुसृत्य श्रीसीतारामशर्मणा विरचितं श्रीमद् हनुमद्रक्षास्तोत्रं सम्पूर्णम्।